मम नाम प्रतीक्षा। अद्य वयं भवद्भ्यः कक्षायाम् एकस्य शिक्षकस्य छात्रस्य च वार्तालापं प्रस्तुतं गच्छामः। अयि छात्रा, अद्य वयं प्रश्नोत्तरी माध्यमेन क्रीडामः। यः उत्तरति स खलु ज्ञानपतिः। पश्यामः क भवति ज्ञानपतिः। वदतः दोषे रचय रामायण इति ब्रह्मदेव कम् आदिशत्? आचार्य, अहं वदामि। ऋषिरचि रामायणम् इति ब्रह्मदेव महर्षि वाल्मीकिम् अदर्शत्। शोभनम्। अधुना द्वितीय प्रश्न। महाभारत किं लिखितं? आचार्य, महाभारतं गणेशेन लिखितं। बहु सम्यक्। महर्षि व्यासेन महाभारत रचितं। गणेशेन कथं लिखितं? अधुना तृतीय प्रश्नः। भगवान् सूर्यः कस्मै कवचकुण्डलानि दत्तवान्? आचार्य, अहं वदामि। भगवान् सूर्यः कर्णाय कवचकुण्डलानि दत्तवान्। उत्तमम्। अर्जुनः पाशुपतास्त्रं कस्मात् प्राप्तवान्? आचार्य, अर्जुनः पाशुपतास्त्रं शङ्करात् प्राप्तवान्। शोभनं। युष्माकं सामान्यज्ञानम् उत्तममस्ति। भवन्तः सर्वेपि ज्ञानवन्तः भवन्तु।